समस्तपापनाशन श्रीविष्णुस्तोत्रम्। पुष्कर उवाच। परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं। चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुर्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयसंस्थितः। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यायतो हरित्यत्पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं। जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज। ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयाघन्नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमन्नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्ध्यातः पापं प्रशमयाच्युत। यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव। नामत्रयोच्चारणतः स्वप्ने यातुममक्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव। पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव। यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जाग्रद्यदा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत्स्वल्पमपि यतस्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्ववासुदेवानुकीर्तनात्। परमं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु। यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं। सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वधं। माहात्म्यं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यस्तोत्रं सर्वाघमर्दनं। प्रायश्चित्तमगौगानां स्तोत्रं व्रतकृते वरं। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकं। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। अग्नेयमहापुराणे सर्वपापप्रायश्चित्तं पापनाशनं स्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। अथ श्रीनारायण कवचम्। राजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं। यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्याहं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः। कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भयागते।
पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादि अकारान्तामङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातराव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण्ढ उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकरक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टीन्
धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः शविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणवर्मकथनं सम्पूर्णम्। श्रीविष्णुरपामार्जनकवचम्। पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वासुदेवस्तथोत्तरे ऐशान्यां रक्षताद्विष्णुराग्नेयां च जनार्दनः नैऋत्यां पद्मनाभस्तु वायव्यां मधुसूदनः ऊर्ध्वं गोवर्धनोद्धर्ता ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अव्यग्रचित्तः कुर्वीत न्यासकर्मं यथाविधि अंगुष्ठाग्रे तु गोविन्दं तर्जन्यां तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं
कनिष्ठायां न्यसेद्विष्णुं करपृष्ठे तु वामनम् एवमेवाङ्गुलिन्यासः पश्चादङ्गेषु विन्यसेत् शिखायां केशवं न्यस्य मूर्धि नारायणं न्यसेत् माधवं च ललाटे तु गोविन्दं तु भुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं कर्णयोर्मधुसूदनं त्रिविक्रम कण्ठमूले वामनं तु कपोलयोः नासारन्ध्रद्वये चापि श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे हृषीकेशं पद्मनाभं तथा धरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च ताल्लवोश्चैव गदाधरं वैकुण्ठं करमध्ये तु अनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रो विन्यसेत् पुरुषोत्तमं वामे भुजे महायोगं राघवं हृदि विन्यसेत् कुक्षौ पृथ्वीधरं चैव पार्श्वयोः केशवं न्यसेत् वक्षस्थले माधवं च कच्छयोर्योगसायिनं पीताम्बरं स्तनतटे हरिं नाभ्यां तु विन्यसेत् दक्षिणे तु करे देवं ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये जनार्दनं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोरपि वामकुक्षौ वारिजाक्षं दक्षिणे जलसायिनं स्वयंभुवं मेढ्रमध्ये ऊर्ध्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरमृतं न्यसेत् गुल्फयोर्नारसिंहं च पादयोरमितत्विषम् अङ्गुलीषु श्रीधरं च पद्माक्षं सर्वसन्धिषु नखेषु माधवं चैव न्यसेत् पादतलेच्युतं रोमकूपे गुडाकेशं कृष्णं रक्तास्थिमज्जसु मनोबुद्ध्योरहङ्कारे चित्ते न्यस्य जनार्दनम् अच्युतानन्तगोविन्दान् वातपित्तकफेषु च एवं न्यासविधिं कृत्वा यत्कार्यं दुजतच्छृणु पादमूले तु देवस्य शङ्खं चैव तु विन्यसेत् वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थले न्यस्य चक्रं चैव तु पृष्ठतः श्रीवत्समुरसिन्यस्य पञ्चाङ्गं कवचं न्यसेत् आपादमस्तकं चैव विन्यसेत् पुरुषोत्तमम् एवं न्यासविधिं कृत्वा साक्षान्नारायणो भवेत् तनुर्विष्णुमयी तस्य यत्किञ्चन्न सभासते अपामार्जनको न्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष सनातनः वैष्णवेनु तु कर्तव्यः सर्वसिद्धिप्रदायकः विष्णुस्तदूर्ध्वं रक्षेत्तु वैकुण्ठो विदिशो दिशः पातु मां सर्वतो रामो धन्धी चक्री च केशवः एतत् समस्तं विन्यस्य पश्चान्यमन्त्रान् प्रयोजयेत् ॐ नमो भगवते क्लेशापहर्त्रे नमः पूजाकाले तु देवस्य जपकाले तथैव च होमकाले च कर्तव्यं त्रिसन्ध्यासु च नित्यशः आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यत् सुखतरं लोके तत्सर्वं प्राप्नुयान्नरः एवं भक्त्या समभ्यर्च्य हरिं सर्वार्थदायकम् अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति श्रीविष्णुलोकं स गच्छत्यों नमः इति। श्री विष्णुरपामार्जन कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री विष्णु। समस्त पापनाशन श्री विष्णु स्तोत्रम। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुर्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयसंस्थितः करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यायतो हरित्यत्पापं स्वप्ने दृष्टस्तु भावनात्
तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघन्नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमन्नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशमयाच्युत यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः स्वप्ने यातुममक्षयम् शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जाग्रद्यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत्स्वल्पमपि यतस्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्ववासुदेवानुकीर्तनात् परमं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वधं माहात्म्यं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापे कृते जप्यस्तोत्रं सर्वाघमर्दनं प्रायश्चित्तमगौगानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकं ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये अग्नेयमहापुराणे सर्वपापप्रायश्चित्तं पापनाशनं स्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। अथ श्रीनारायण कवचम राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्याहं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्मा सन्नहेद्भयागते पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादि अकारान्ता मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ
हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाणदधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण्ढ उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकरक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो
विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः शविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणवर्मकथनं सम्पूर्णम्। श्रीविष्णुरपामार्जनकवचम्। पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वासुदेवस्तथोत्तरे ऐशान्यां रक्षताद्विष्णुराग्नेयां च जनार्दनः नैऋत्यां पद्मनाभस्तु वायव्यां मधुसूदनः ऊर्ध्वं गोवर्धनोद्धर्ता ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अव्यग्रचित्तः कुर्वीत न्यासकर्मं यथाविधि अङ्गुष्ठाग्रे तु गोविन्दं तर्जन्यां तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं कनिष्ठायां नसेद्विष्णुं करपृष्ठे तु वामनम् एवमेवाङ्गुलिन्यासः पश्चादङ्गेषु विन्यसेत् शिखायां केशवं न्यस्य मूर्धि नारायणं न्यसेत् माधवं च ललाटे तु गोविन्दं तु भुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं कर्णयोर्मधुसूदनं त्रिविक्रम कण्ठमूले वामनं तु कपोलयोः नासारन्ध्रद्वये चापि श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे हृषीकेशं पद्मनाभं तथा धरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च ताल्लवोश्चैव गदाधरं वैकुण्ठं करमध्ये तु अनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रो विन्यसेत् पुरुषोत्तमं वामे भुजे महायोगं राघवं हृदि विन्यसेत् कुक्षौ पृथ्वीधरं चैव पार्श्वयोः केशवं न्यसेत्
वक्षस्थले माधवं च कच्छयोर्योगसायिनं पीताम्बरं स्तनतटे हरिं नाभ्यां तु विन्यसेत् दक्षिणे तु करे देवं ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये जनार्दनं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोरपि वामकुक्षौ वारिजाक्षं दक्षिणे जलसायिनं स्वयंभुवं मेढ्रमध्ये ऊर्ध्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरमृतं न्यसेत् गुल्फयोर्नारसिंहं च पादयोरमितत्विषम् अङ्गुलीषु श्रीधरं च पद्माक्षं सर्वसन्धिषु नखेषु माधवं चैव न्यसेत् पादतलेच्युतं रोमकूपे गुडाकेशं कृष्णं रक्तास्थिमज्जसु मनोबुद्ध्योरहङ्कारे चित्ते न्यस्य जनार्दनम् अच्युतानन्तगोविन्दान् वातपित्तकफेषु च एवं न्यासविधिं कृत्वा यत्कार्यं दुजतच्छृणु पादमूले तु देवस्य शङ्खं चैव तु विन्यसेत् वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थले न्यस्य चक्रं चैव तु पृष्ठतः श्रीवत्समुरसिन्यस्य पञ्चाङ्गं कवचं न्यसेत् आपादमस्तकं चैव विन्यसेत् पुरुषोत्तमम् एवं न्यासविधिं कृत्वा साक्षान्नारायणो भवेत् तनुर्विष्णुमयी तस्य यत्किञ्चन्न सभासते अपामार्जनको न्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष सनातनः वैष्णवेनु तु कर्तव्यः सर्वसिद्धिप्रदायकः विष्णुस्तदूर्ध्वं रक्षेत्तु वैकुण्ठो विदिशो दिशः पातु मां सर्वतो रामो धन्धी चक्री च केशवः एतत् समस्तं विन्यस्य पश्चान्यमन्त्रान् प्रयोजयेत् ॐ नमो भगवते क्लेशापहर्त्रे नमः पूजाकाले तु देवस्य जपकाले तथैव च होमकाले च कर्तव्यं त्रिसन्ध्यासु च नित्यशः आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यत् सुखतरं लोके तत्सर्वं प्राप्नुयान्नरः एवं भक्त्या समभ्यर्च्य हरिं सर्वार्थदायकम् अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति श्रीविष्णुलोकं स गच्छत्यों नमः इति। श्री विष्णुरपामार्जन कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री विष्णु। समस्त पापनाशन श्री विष्णु स्तोत्रम। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुर्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयसंस्थितः करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यायतो हरित्यत्पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम् सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघन्नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमन्नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशमयाच्युत यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता
जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः स्वप्ने यातुममक्षयम् शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वाकृतं मम माधव यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जाग्रद्यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत्स्वल्पमपि यतस्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्ववासुदेवानुकीर्तनात् परमं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वधं माहात्म्यं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापे कृते जप्यस्तोत्रं सर्वाघमर्दनं प्रायश्चित्तमगौगानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकं ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। अग्नेयमहापुराणे सर्वपापप्रायश्चित्तं पापनाशनं स्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। अथ श्रीनारायण कवचम राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथाइनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्याहं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्मा सन्नहेद्भयागते पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादि अकारान्ता मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्
मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेह कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण्ढ उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषेर्हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र एषः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकरक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन
स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः शविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणवर्मकथनं सम्पूर्णम्। श्रीविष्णुरपामार्जनकवचम्। पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वासुदेवस्तथोत्तरे ऐशान्यां रक्षताद्विष्णुराग्नेयां च जनार्दनः नैऋत्यां पद्मनाभस्तु वायव्यां मधुसूदनः ऊर्ध्वं गोवर्धनोद्धर्ता ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अव्यग्रचित्तः कुर्वीत न्यासकर्मं यथाविधि अङ्गुष्ठाग्रे तु गोविन्दं तर्जन्यां तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं कनिष्ठायां नसेद्विष्णुं करपृष्ठे तु वामनम् एवमेवाङ्गुलिन्यासः पश्चादङ्गेषु विन्यसेत् शिखायां केशवं न्यस्य मूर्धि नारायणं न्यसेत् माधवं च ललाटे तु गोविन्दं तु भुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं कर्णयोर्मधुसूदनं त्रिविक्रम कण्ठमूले वामनं तु कपोलयोः नासारन्ध्रद्वये चापि श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे हृषीकेशं पद्मनाभं तथा धरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च ताल्लवोश्चैव गदाधरं वैकुण्ठं करमध्ये तु अनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रो विन्यसेत् पुरुषोत्तमं वामे भुजे महायोगं राघवं हृदि विन्यसेत् कुक्षौ पृथ्वीधरं चैव पार्श्वयोः केशवं न्यसेत् वक्षस्थले माधवं च कच्छयोर्योगसायिनं पीताम्बरं स्तनतटे हरिं नाभ्यां तु विन्यसेत् दक्षिणे तु करे देवं ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये जनार्दनं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोरपि वामकुक्षौ वारिजाक्षं दक्षिणे जलसायिनं स्वयंभुवं मेढ्रमध्ये ऊर्ध्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरमृतं न्यसेत् गुल्फयोर्नारसिंहं च पादयोरमितत्विषम् अङ्गुलीषु श्रीधरं च पद्माक्षं सर्वसन्धिषु नखेषु माधवं चैव न्यसेत् पादतलेच्युतं रोमकूपे गुडाकेशं कृष्णं रक्तास्थिमज्जसु मनोबुद्ध्योरहङ्कारे चित्ते न्यस्य जनार्दनम् अच्युतानन्तगोविन्दान् वातपित्तकफेषु च एवं न्यासविधिं कृत्वा यत्कार्यं दुजतच्छृणु
पादमूले तु देवस्य शङ्खं चैव तु विन्यसेत् वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थले न्यस्य चक्रं चैव तु पृष्ठतः श्रीवत्समुरसिन्यस्य पञ्चाङ्गं कवचं न्यसेत् आपादमस्तकं चैव विन्यसेत् पुरुषोत्तमम् एवं न्यासविधिं कृत्वा साक्षान्नारायणो भवेत् तनुर्विष्णुमयी तस्य यत्किञ्चन्न सभासते अपामार्जनको न्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष सनातनः वैष्णवेनु तु कर्तव्यः सर्वसिद्धिप्रदायकः विष्णुस्तदूर्ध्वं रक्षेत्तु वैकुण्ठो विदिशो दिशः पातु मां सर्वतो रामो दन्धी चक्री च केशवः एतत् समस्तं विन्यस्य पश्चान्यमन्त्रान् प्रयोजयेत् ॐ नमो भगवते क्लेशापहर्त्रे नमः पूजाकाले तु देवस्य जपकाले तथैव च होमकाले च कर्तव्यं त्रिसन्ध्यासु च नित्यशः आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यत् सुखतरं लोके तत्सर्वं प्राप्नुयान्नरः एवं भक्त्या समभ्यर्च्य हरिं सर्वार्थदायकम् अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति श्रीविष्णुलोकं स गच्छत्यों नमः इति। श्री विष्णुरपामार्जन कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री विष्णु। समस्त पापनाशन श्री विष्णु स्तोत्रम। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुर्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मय संस्थितः करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यायतो हरित्यत्पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम् सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघन्नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमन्नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशमयाच्युत यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः स्वप्ने यातु ममक्षयम् शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जाग्रद्यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत्स्वल्पमपि यतस्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्ववासुदेवानुकीर्तनात् परमं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वधं माहात्म्यं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि
शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापे कृते जप्यस्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तमगौगानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। अग्नेयमहापुराणे सर्वपापप्रायश्चित्तं पापनाशनं स्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। अथ श्रीनारायण कवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं। यथा तथाइनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्याहं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः। कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा सन्नहेद्भयागते। पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया। प्रणवादि अकारान्ता मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि। सकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं। विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां। न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप। पाषाण्दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनोऽव्यात्। त्रिविक्रमः खेवतु विश्वरूपः। दुर्गे स्वटव्याजिमुखादिषु प्रभुः। पायान् नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं। दिशो विनेदुर्न्यपतश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः। स्वदष्ट्रयोनीतधरो वराहः। रामोद्रिकूटे स्वथ विप्रवासे। सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात्रमादान्। नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः। पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारो वतु कामदेवात्। धयशीर्षां मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात्। कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात्। द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताञ्जनान्ताद्। बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात्। बुद्धस्तु पाखण्डगणप्रमादात्। कल्किः कलेह कालमलात् प्रपातु।
धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण्ढ उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषेर्हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र एषः प्रत्यूष एषोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकरक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः
शविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणवर्मकथनं सम्पूर्णम्। श्रीविष्णुरपामार्जनकवचम्। पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वासुदेवस्तथोत्तरे ऐशान्यां रक्षताद् विष्णुराग्नेयां च जनार्दनः नैऋत्यां पद्मनाभस्तु वायव्यां मधुसूदनः ऊर्ध्वं गोवर्धनोद्धर्ता ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अव्यग्रचित्तः कुर्वीत न्यासकर्मं यथाविधि अङ्गुष्ठाग्रे तु गोविन्दं तर्जन्यां तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं कनिष्ठायां नसेद्विष्णुं करपृष्ठे तु वामनम् एवमेवाङ्गुलिन्यासः पश्चादङ्गेषु विन्यसेत् शिखायां केशवं न्यस्य मूर्धि नारायणं न्यसेत् माधवं च ललाटे तु गोविन्दं तु भुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं कर्णयोर्मधुसूदनं त्रिविक्रम कण्ठमूले वामनं तु कपोलयोः नासारन्ध्रद्वये चापि श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे हृषीकेशं पद्मनाभं तथा धरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च ताल्लवोश्चैव गदाधरं वैकुण्ठं करमध्ये तु अनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रो विन्यसेत् पुरुषोत्तमं वामे भुजे महायोगं राघवं हृदि विन्यसेत् कुक्षौ पृथ्वीधरं चैव पार्श्वयोः केशवं न्यसेत् वक्षस्थले माधवं च कच्छयोर्योगसायिनं पीताम्बरं स्तनतटे हरिं नाभ्यां तु विन्यसेत् दक्षिणे तु करे देवं ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये जनार्दनं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोरपि वामकुक्षौ वारिजाक्षं दक्षिणे जलसायिनं स्वयंभुवं मेढ्रमध्ये ऊर्ध्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरमृतं न्यसेत् गुल्फयोर्नारसिंहं च पादयोरमितत्विषम् अङ्गुलीषु श्रीधरं च पद्माक्षं सर्वसन्धिषु नखेषु माधवं चैव न्यसेत् पादतलेच्युतं रोमकूपे गुडाकेशं कृष्णं रक्तास्थिमज्जसु मनोबुद्ध्योरहङ्कारे चित्ते न्यस्य जनार्दनम् अच्युतानन्तगोविन्दान् वातपित्तकफेषु च एवं न्यासविधिं कृत्वा यत्कार्यं दुजतच्छृणु पादमूले तु देवस्य शङ्खं चैव तु विन्यसेत् वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थले न्यस्य चक्रं चैव तु पृष्ठतः श्रीवत्समुरसिन्यस्य पञ्चाङ्गं कवचं न्यसेत् आपादमस्तकं चैव विन्यसेत् पुरुषोत्तमम् एवं न्यासविधिं कृत्वा साक्षान्नारायणो भवेत् तनुर्विष्णुमयी तस्य यत्किञ्चन्न सभासते अपामार्जनको न्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष सनातनः वैष्णवेनु तु कर्तव्यः सर्वसिद्धिप्रदायकः विष्णुस्तदूर्ध्वं रक्षेत्तु वैकुण्ठो विदिशो दिशः पातु मां सर्वतो रामो धन्धी चक्री च केशवः एतत् समस्तं विन्यस्य पश्चान्यमन्त्रान् प्रयोजयेत्। ॐ नमो भगवते क्लेशापहर्त्रे नमः।
पूजाकाले तु देवस्य जपकाले तथैव च होमकाले च कर्तव्यं त्रिसन्ध्यासु च नित्यशः आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यत् सुखतरं लोके तत्सर्वं प्राप्नुयान्नरः एवं भक्त्या समभ्यर्च्य हरिं सर्वार्थदायकम् अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति श्रीविष्णुलोकं स गच्छत्यों नमः इति। श्री विष्णुरपामार्जन कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री विष्णु। समस्त पापनाशन श्री विष्णु स्तोत्रम। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते नृणां चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थमहङ्कारगतिं हरिं चित्तस्थमि समव्यक्तमनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुर्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयसंस्थितः करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यायतो हरित्यत्पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्रणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परम् सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षज ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यातं समयाघन्नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमन्नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशमयाच्युत यथा पराह्ने सायाह्ने मध्याह्ने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः स्वप्ने यातुममक्षयम् शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशमयाद्यत्वं वाक्कृतं मम माधव यद्भुञ्जन् यत्स्वपंस्तिष्ठन् गच्छन् जाग्रद्यदा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत्स्वल्पमपि यतस्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्ववासुदेवानुकीर्तनात् परमं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णौ यत्पापं तत्प्रणश्यतु यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूरयस्तत्पदं विष्णोस्तत्सर्वं समयत्वधं माहात्म्यं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यस्तोत्रं सर्वाघमर्दनं प्रायश्चित्तमगौगानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकं ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। अग्नेयमहापुराणे सर्वपापप्रायश्चित्तं पापनाशनं स्तोत्रं संपूर्णम्। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव। अथ श्रीनारायण कवचम। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्
भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथाइनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्याहं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा सन्नहेद्भयागते पादयो जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादि अकारान्ता मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोनीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् धयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातराव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण्ढ उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि
भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकरक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातुधानप्रमथप्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षूर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेस्य सञ्जसायेन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् सा विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र दुजक्षयः गगनान्यपतत् सद्यः शविमानो ह्यवाक्षिराः सबालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। श्रीनारायणवर्मकथनं सम्पूर्णम्। श्रीविष्णुरपामार्जनकवचम्। पूर्वे नारायणः पातु वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु वासुदेवस्तथोत्तरे
ऐशान्यां रक्षताद् विष्णुराग्नेयां च जनार्दनः नैऋत्यां पद्मनाभस्तु वायव्यां मधुसूदनः ऊर्ध्वं गोवर्धनोद्धर्ता ह्यधरायां त्रिविक्रमः एताभ्यो दशदिग्भ्यश्च सर्वतः पातु केशवः एवं कृत्वा तु दिग्बन्धं विष्णुं सर्वत्र संस्मरेत् अभ्यग्रचित्तः कुर्वीत न्यासकर्मं यथाविधि अङ्गुष्ठाग्रे तु गोविन्दं तर्जन्यां तु महीधरं मध्यमायां हृषीकेशमनामिक्यां त्रिविक्रमं कनिष्ठायां नसेद्विष्णुं करपृष्ठे तु वामनम् एवमेवाङ्गुलिन्यासः पश्चादङ्गेषु विन्यसेत् शिखायां केशवं न्यस्य मूर्धि नारायणं न्यसेत् माधवं च ललाटे तु गोविन्दं तु भुवोर्न्यसेत् चक्षुर्मध्ये न्यसेद्विष्णुं कर्णयोर्मधुसूदनं त्रिविक्रम कण्ठमूले वामनं तु कपोलयोः नासारन्ध्रद्वये चापि श्रीधरं कल्पयेद्बुधः उत्तरोष्ठे हृषीकेशं पद्मनाभं तथा धरे दामोदरं दन्तपङ्क्तौ वाराहं चुबुके तथा जिह्वायां वासुदेवं च ताल्लवोश्चैव गदाधरं वैकुण्ठं करमध्ये तु अनन्तं नासिकोपरि दक्षिणे तु भुजे विप्रो विन्यसेत् पुरुषोत्तमं वामे भुजे महायोगं राघवं हृदि विन्यसेत् कुक्षौ पृथ्वीधरं चैव पार्श्वयोः केशवं न्यसेत् वक्षस्थले माधवं च कच्छयोर्योगसायिनं पीताम्बरं स्तनतटे हरिं नाभ्यां तु विन्यसेत् दक्षिणे तु करे देवं ततः सङ्कर्षणं न्यसेत् वामे रिपुहरं विद्यात् कटिमध्ये जनार्दनं पृष्ठे क्षितिधरं विद्यादच्युतं स्कन्धयोरपि वामकुक्षौ वारिजाक्षं दक्षिणे जलसायिनं स्वयंभुवं मेढ्रमध्ये ऊर्ध्वोश्चैव गदाधरं जानुमध्ये चक्रधरं जङ्घयोरमृतं न्यसेत् गुल्फयोर्नारसिंहं च पादयोरमितत्विषम् अङ्गुलीषु श्रीधरं च पद्माक्षं सर्वसन्धिषु नखेषु माधवं चैव न्यसेत् पादतलेच्युतं रोमकूपे गुडाकेशं कृष्णं रक्तास्थिमज्जसु मनोबुद्ध्योरहङ्कारे चित्ते न्यस्य जनार्दनम् अच्युतानन्तगोविन्दान् वातपित्तकफेषु च एवं न्यासविधिं कृत्वा यत्कार्यं दुजतच्छृणु पादमूले तु देवस्य शङ्खं चैव तु विन्यसेत् वनमालां हृदिन्यस्य सर्वदेवाभिपूजितां गदां वक्षस्थले न्यस्य चक्रं चैव तु पृष्ठतः श्रीवत्समुरसिन्यस्य पञ्चाङ्गं कवचं न्यसेत् आपादमस्तकं चैव विन्यसेत् पुरुषोत्तमम् एवं न्यासविधिं कृत्वा साक्षान्नारायणो भवेत् तनुर्विष्णुमयी तस्य यत्किञ्चन्न सभासते अपामार्जनको न्यासः सर्वव्याधिविनाशनः आत्मनश्च परस्यापि विधिरेष सनातनः वैष्णवेनु तु कर्तव्यः सर्वसिद्धिप्रदायकः विष्णुस्तदूर्ध्वं रक्षेत्तु वैकुण्ठो विदिशो दिशः पातु मां सर्वतो रामो धन्धी चक्री च केशवः एतत् समस्तं विन्यस्य पश्चान्यमन्त्रान् प्रयोजयेत् ॐ नमो भगवते क्लेशापहर्त्रे नमः पूजाकाले तु देवस्य जपकाले तथैव च होमकाले च कर्तव्यं त्रिसन्ध्यासु च नित्यशः आयुरारोग्यमैश्वर्यं ज्ञानं वित्तं फलं लभेत् यद्यत् सुखतरं लोके तत्सर्वं प्राप्नुयान्नरः एवं भक्त्या समभ्यर्च्य हरिं सर्वार्थदायकम् अभयं सर्वभूतेभ्यो विष्णुलोकं स गच्छति श्रीविष्णुलोकं स गच्छत्यों नमः इति। श्री विष्णुरपामार्जन कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री विष्णु।